श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिं हवामहे कविं कवीना भुवमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचभिर्वाचिनीपते धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भ्रातरग्निं भ्रातरिन्द्रकं हवामहे प्रातर्मित्रा वरुणः प्रातरश्विनः प्रातर्जितं भूषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितभगमुग्रगुं हुवेम वयं पुत्रमदितेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजासिद्ध्यं भगं भक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुत भदतन्नः भगप्रणोधनयगो विरश्वैः भगप्ररभिर्भवन्तः स्यामः उतेदानीं भगवन्तः स्यामः उत प्रविद्धौतमध्येऽन्नः उथोदिता भगवन् सूर्यश्च वयं देवानागं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वा भगः सर्वहिज्यो हविमि षडो भगपुर एताववेह शमद्भरायोषशो नमन्था दधिघ्रावे वसुतये पथाय अर्वाचीर्णं वसुभिधं वहन्नः रसमिवाश्वाभाजिनः वहन्तुर्अश्वावतेर्गौमतेर्न उषाशः वीरमतेर्सदमुच्चन्तु भद्राः धृतं दुहानागुं विश्वतप्रवेनः यूयं पादस्वस्तिभिः सदानः योमाग्नेर्भागिरघुं सन्तमता भागं शुगेर्षते अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं थेथा पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते य एवं वेधा योपामायतनं वेधा आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते योऽग्निरायतनं वेधा आयतनवान् भवते आपो वाग्निरायतनम् आयतनवान् भवते य एवं वेधा योपामायतनं वेधा आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेधा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेधा योपामायतनं वेधा आयतनवान् भवति हसो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेधा आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेधा योपामायतनं वेधा आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेधा आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति
एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो अप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीय साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो हरेण नाखं निहितं गुहायां बिभ्राजते तद् यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगाध्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे नखरं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसर्गस्थं तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। हरिः ओम्। गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ सुरमुनिवन्दित गुणशीला सुरमुनिवन्दित गुणशीला गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ सुरमुनिवन्दित गुणशीला सुरमुनिवन्दित गुणशीला गजमुख
सुरमुनी वंदित गुणशीला सुरमुनी वंदित गुणशीला सुरमुनी वंदित गुणशीला सुरमुनी वंदित गुणशीला गजमुख गजमुख गणनाथ गजमुख गणनाथ सुरमुनी वंदित गुणशीला गजमुख गजमुख गणनाथ गजमुख गजमुख गणनाथ सुरमुनी वंदित गुणशीला गजमुख गजमुख गणनाथ सुरमुनी वंदित गुणशीला सुरमुनी वंदित गुणशीला गजमुख गजमुख गणनाथ शिर्डी महादेवा देवा शिर्डी महादेवा शिर्डी महादेवा देवा शिर्डी महादेवा शांती प्रेम का गुरुनाथा शिर्डी पुरी वाचा देवा शिर्डी पुरी वाचा देवा शिर्डीचे साईनाथ गुरुनाथा शिर्डीचे साईनाथ गुरुदेवा शिर्डीचे साईनाथ गुरुदेवा देवा शांती प्रेमचा गुरुनाथा शिर्डी पुरी वाचा देवा शिर्डीचे साईनाथ गुरुनाथा शिर्डीचे साईनाथ गुरुदेवा शिर्डीचे साईनाथ गुरुनाथा शिर्डीचे साईनाथ गुरुदेवा गुरुदेव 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 सिंहवाहिनी साई नारायणी सिंहवाहिनी साई
मंगलकारिणी मुक्तिप्रदायिनी मंगलकारिणी मोक्षप्रदायिनी पद्मभूषितांगकाय चंद्रशेखरा पद्मभूषितांगकाय चंद्रशेखरा बालनेत्रशूलधारिताय शंकरा
सांग साई चंद्रशेखरा साई हरतिक बाबा हरतिक बाबा
शांति समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ